नमस्ते वार्ता संस्कृतं प्रति स्वागतम् ईमत्र दुर्गा आदौ प्रमुखवार्ताः। अद्य केरळराष्ट्रस्य जन्मवार्षिकदिनं भवति। केरलं रूपीकृत्य अद्य 68 वर्षाणि पूर्तीक्रियते। अधिजीवनस्य तथा आत्मविश्वासस्य नूतनचिन्तासरण्या अद्य केरळस्य जन्मदिनम् आघोषं कुर्वन्ति केरळीयाः। बंग्लादेशस्थ हिन्दुजनानाम् उपरि प्रवर्तम् आक्रमणम् अवलम्ब्य डोनाल्ड ट्रम्प लोके सर्वत्र विद्यमानान् हिन्दुजनान् अवगणनां करोति इत्यपि ट्रम्प। इराक् राष्ट्रात् इस्रायेल् राष्ट्रं विरुध्य पुनरपि आक्रमणं प्रवर्तम्। इराक् देशस्य ड्रोन् द्वयमपि रक्तसमुद्रे नाशोन्मुखरीत्या पतितम् इति इस्रायेल् प्रतिरोधसेना। वार्ताः विस्तरेण। अद्य केरळसंस्थानस्य जन्मवार्षिकदिनं भवति। केरलं रूपीकृत्य अद्य 68 वर्षाणि पूर्तीक्रियते। अधिजीवनस्य तथा आत्मविश्वासस्य नूतनचिन्तासरण्या अद्य केरळस्य जन्मदिनम् आघोषं कुर्वन्ति केरळीयाः। सर्वेभ्यः जनं टीवी माध्यमस्य केरळजन्मवार्षिक आशंसा। उत्तर-900-1सहस्रतमे वर्षे तिरुक्कोच्चि संस्थानं रूपीकृतम्। काले अस्मिन् च मलबार् मद्रास् प्रेसिडेन्सिनः भागम् आसीत्। 15-900-1सहस्रतमे वर्षे नवम्बर् मासे प्रथमदिनाङ्के मलबार् कोच्चि तिरुविदाङ्कूर् प्रदेशः एकीकृत केरळसंस्थानं रूपीकृतम्। वर्णव्यवस्थायाः दुष्प्रभावेन बाधितुं केरळ नवोत्थानपदं सुनितान् परिवर्तन नायकान् च दिनास्मान् स्मरति। शतकं यावत् सम्पन्न नवोत्थानात् सम्पूर्ण साक्षरतापर्यन्तं लोकाय मातृका जातं केरळं। राष्ट्रीय सामूहिक समस्याः रोगादि दुरितान् च अधिजीवनं कृत्वा अधिके याति केरळ सर्वेभ्यः केरळराज्य रूपीकरण दिनाशंसाः। वार्तादलं जनम्। इराक् राष्ट्रात् इस्रायेल् राष्ट्रं विरुध्य पुनरपि आक्रमणं प्रवर्तम्। इराक् देशस्य ड्रोन् द्वयम् अपि रक्तसमुद्रे नाशोन्मुखरीत्या पतितम् इति इस्रायेल् प्रतिरोधसेना अवोचत्। अक्रमस्य दायित्वम् इराक् राष्ट्रस्थ इस्लामिक् रेसिस्टेन्स् स्व्यकरोत्। अस्मिन्नेव अवसरे पश्चिमेष्यायां समाधानस्य पुनഃस्थापनाय आवश्यकप्रक्रमाणि प्रचलन्ति। बंग्लादेशस्थ हिन्दुजनानाम् उपरि प्रवर्तम् आक्रमणम् अवलम्ब्य डोनाल्ड ट्रम्प लोके सर्वत्र विद्यमानान् हिन्दुजनान् अवगणनां करोति इत्यपि ट्रम्प। हिन्दुजनानां मतविरुद्धाक्रमणं प्रतिरोधं करिष्यति इत्यपि ट्रम्प अवोचत्। तस्मिन्नेव अवसरे नौवाडास्थाने निर्वाचनावसरे अनधिकृतरीत्या बहिस्तात् राष्ट्रम् आगतानां विषयं ट्रम्प अवोचत्। कमला हारिस् लास् वेगास् स्थाने तथा नेवाडायाम् अपि अद्य प्रचारणाय आगमिष्यति। वंगदेशे प्रचलन् हिन्दू वंशहत्यां रूक्षं विमर्शयत् डोनाल्ड ट्रम्प। हिन्दू क्रैस्तव न्यूनपक्ष धर्म विभागाः पीडिताः सन्ति। धर्मविश्वासस्य नाम्नि प्रचलन् अत्याचारं विरोधयति इति ट्रम्पेण उदीरितम्। कमला बैडन् च विश्वस्तरीयान् हैन्दवान् विगणतयाम् इति ट्रम्प अवोचत्। नेवाडायाः निर्वाचनमेलने अधिनिवेशविषयम् उन्नाद ट्रम्प। अमेरिका अधिनिवेशकारैः पूरितम् इति अयं प्रस्तौत्। आतङ्कताविरुद्धनये उन्नति ट्रम्प गतदिने भारतम् इस्लामिक उद्घूर्णतां प्रति संघर्षम् अचरीति ट्रम्प उक्तवान्। स्विङ्ग् स्वान्तेषु प्रचरणं प्रचलति। गतदिने नेवाडायां सम्पन्नकार्यक्रमे ट्रम्प भागम् अभजन्। कमला हारिस् लास् वेगासे नेवाडायाम् अद्य प्रचरणं करोति। स्थानार्थनाय स्पर्धा वर्धयति। कमला हारिस् च प्रचारणसामर्थ्यं प्रकटयति। अन्तिमघट्टे सान्निध्यकरणाय प्रयतते उभावपि अभ्यर्थिनौ। वार्तादलं जनम्। भारतस्य अनलोग स्पेस् मिशन् प्रवर्तनम् आरब्धमस्ति। जम्मूकाश्मीरे ले इत्यस्मिन् स्थाने अनलोग मिशन् सज्जीकृतमस्ति। बहिराकाशग्रहाणां समानമായ अन्तरिक्षं भूप्रकृति च विद्यमानप्रदेशेषु भवति अनलोग यन्त्राणां सज्जीकरणं। बहिराकाशयात्राकाणां परिशीलनाय भवति इयं पद्धतिः। ISRO ह्यूमन् स्पेस् लिमिटेड् केन्द्रं तथा AAKA
स्टुडियो स्पेस् स्टुडियो लडाख् यूनिवर्सिटी IIT बॉम्बे इत्येतानां स्थापनानां सहकरणेन भवति। यन्त्रस्य स्थापनं लडाख् ऑटोनमस् हिल्स् डेवलप्मेण्ट् कौन्सिल् इत्यस्य सहयोगः अपि पद्धतिनिर्वहणाय भवति। मुनम्बं वഖഫ് अधिनिवेशं विरुद्ध्य प्रदेशवासिभिः दत्त हर्जी उच्चन्यायालयेन अद्य पुनरपि परिगणयिष्यति। हर्जीविषये पूर्वमेव विरुद्ध कक्षिस्थाने विद्यमान कोळिकोड फारूक् कॉलेज् मानेजिंग् समितेः कृते उच्चन्यायालयेन पत्रं प्रेषितम् आसीत्। हर्जीजनानां भूमिः वഖഫ് द्वारा पञ्जीकरणं कृत प्रक्रमः अडियन्तरदृष्ट्या स्थगनीयम् इत्येतत् एव आവശ്यम्। കേന്ദ്ര വാഖഫ് നിയമस्य വിഭിന്നഭാഗാः ഭരണഘടനാവിരുദ്ധ്യ പ്രഖ്യാപയിതും ആവശ്യമുന്നയിയ ആസീത് ഹർജി അന്യപക്ഷീയ കോഴിക്കോട് ഫറൂഖ് കോളേജ് മാനേജ്മെന്റ് കമ്മിറ്റി ഭൂമിനः പൂർവ്വ അവകാശിനः പരമ്പരാഗതജനാः നസീർ സേഠ് സഹിതം ജനാനാं പൂർവ്വദിനെ न्यायालयः निर्देशं दत्तम् आसीत्। 1950-901 वर्षे वाकफ नियम आगमनात् पूर्वं फरूഖ് കോളേജ് മാനേജ്മെന്റ്तः 50-901 कालघट्टे हर्जिजनाः भूमिक्रमाः अभवत्। अवसरे अस्मिन् हर्जिजनाः मुनम्बत् 600 परिवार निष्कासितुं वाकफ बोर्ड प्रक्रमः स्वीकृतमिति हर्जी अवदत्। वाकफ बोर्ड भरणघटना साधुना वर्तते। वाकफ बोर्ड CEO रेवेन्यू विभागस्य निर्देशानुसारं गमनागमनरेखाः सहितम् अनुवदनीयं नास्ति इति एतद् भरणघटनाप्रकारम् आविश्यस्य लङ्घनं स्वाभाविकनीति निषेधम् अस्ति इति हर्जिजनाः वादं। दिनं प्रति सप्ताह मुनम्बत् वेळाङ्कण्णिमादापल्लि अङ्गणस्य तीरदेशजनानां वाकफ अधिनिवेशविरुद्ध समयं प्रचलितसमये उच्चन्यायालयं पुनः विषयम् आगता। मुनम्बं निवासिजनाः हर्जिजनाः भूप्रदेशः वाकफेन रजिस्टर् आसीत् प्रक्रमः ताल्कालं रद्द करणीयमिति आवश्यम्। वार्तादलं जनम्। भूमाफिया रूपेण परिवर्तनं कृत्वा वഖഫ് विभागः राज्ये कार्षिकभूमिः पैतृकस्मारकाणि तथा व्यवसायकेन्द्राणि इत्येतानाम् उपरि दृष्टिं कृत्वा वഖഫ് विभागः अधिकानां प्रदेशानां कृते अवकाशवादम् उन्नीय सर्वकारं प्रतिरोधं कर्तुं प्रक्रमः आरब्धः। कर्णाटकायां महाराष्ट्रायां च वഖഫ് भूमिमाफिया एकरयुक्तभूमीनां स्वायत्तीकरणम् अकरोत्। परिस्थिति संरक्षणाय तथा स्त्री सुरक्षायै मनुष्यावकाशाय च प्रयत्नं कृतवती कवयित्री सुगतकुमारी वर्यायाः नवति आघोषम् आरब्धः जातः। सुगतोत्सवम् इति नाम्नि एकवर्षं दीर्घयुक्ता आघोषाणाम् आरम्भं केन्द्रमन्त्री सुरेश गोपी उद्घाटनम् अकरोत्। एर्णाकुलं तिरुवाणियूर् कोचिन् रेफरैस् विद्यालयस्य आसीत् उद्घाटनकार्यक्रमः। दीपावली आघोषस्य वेलायाम् अबुधाबी देशस्थ BAPS हिन्दुमन्दिरे प्रवृत्तायां पूजायां तथा प्रार्थनादिषु सहस्राधिकाः विश्वासिजनाः भागं स्वीकृतवन्तः। मन्दिरमिदं भक्तेभ्यः उद्घाटनं प्रातः दीपावली आघोषं भवति अस्मिन् वर्षे। वार्तासंस्कृतमत्र सम्बन्धते। अग्रिमवार्तासंस्कृतं श्वः सायं 5:15 अधिकवार्तानां दृश्यानां कृते channeltv.com सन्दृश्यतां। शुभं भूयात्।